blessings for healthy and long life. शतमानं भवति शतायुः पुरुषः शतेन्द्रिय आयुष्येवेन्द्रिये प्रतिष्ठति शतमानं भवति शतमानकं शतमानं भवति शतायुः शतायुर्भवति शतमानकं शतमानं भवति शतायुः शतमानमिति शतमानं भवति शतायुः शतायुर्भवति भवति शतायुः पुरुषः शतायुर्भवति शतायुः पुरुषः शतायुः पुरुषः शतेन्द्रियः पुरुषः शतेन्द्रियः शतायुरिति शतायुः पुरुषः शतेन्द्रियः पुरुषः शतेन्द्रिय आयुष्यायुषि शतेन्द्रियः पुरुषः शतेन्द्रिय आयुषि शतेन्द्रिय आयुष्यायुषि शतेन्द्रिय आयुष्येवैवायुषि शतेन्द्रिय आयुष्येव शतेन्द्रिय इति शत इन्द्रियः आयुष्येवैवायुष्यायुष्येवेन्द्रिय इन्द्रिय एवायुष्यायुष्येवेन्द्रिये येवेन्द्रिय इन्द्रिय एवैवेन्द्रिये प्रति इन्द्रिय एवैवेन्द्रिये प्रति इन्द्रिये प्रति इन्द्रिये प्रतिष्ठति प्रति इन्द्रिये प्रतिष्ठति प्रतिष्ठति तिष्ठतीति तिष्ठति